श्रीमद् वाल्मीकि रामायणं बालकाण्डं अष्टषष्टितमः सर्गः। जनकदूतान् स्वयोध्यां प्रविश्य रामकृतधनुर्भञ्जनादि निवेद्य विवाहोत्सवार्थं जनकसन्देशं दशरथाय न्यवेदय। दशरथोऽपि वसिष्ठादिभिः सम्मन्त्र्य सन्निकृष्टाः एव प्रस्थानं निश्चिकाय। जनकेन समादिष्टा दूतास्ते क्लान्तवाहनाः त्रिरात्रमुषिता मार्गे ते योध्यां प्राविशन् पुरीम्। ते राजवचनाद् गत्वा राजवेश्म प्रवेशिताः तदृशुर्देव सङ्काशं वृद्धं दशरथं नृपम्। बद्धाञ्जलिपुटाः सर्वे दूता विगतसाध्वसाः राजानं प्रश्रितं वाक्यम् अब्रुवन् मधुराक्षरम्। मैथिलो जनको राजा साह्निहोत्र पुरस्कृतः मुहुर्मुहुर्मधुरया स्नेहसंरक्तया गिरा कुशलं चाव्ययं चैव सोपाध्याय पुरोहितं। जनकस्त्वां महाराजा पृच्छते सपुरःसरम् पृष्ट्वा कुशलमव्यग्रं वैदेहो मिथिलाधिपः कौशिकानुमते वाक्यं भवन्तमिदमब्रवीत्। पूर्वं प्रतिज्ञा विदिता वीर्यशुल्का ममात्मजा राजानश्च कृतामर्षा निर्वीर्यां विमुखीकृताः। सेयं मम श्रुता राजन् विश्वामित्रपुरस्कृतैः यदृच्छ्यागतैर्राजन् निर्जिता तव पुत्रकैः। तत्रत्नं धनुर्दिव्यं मध्ये भग्नं महात्मना रामेण हि महाबाहो महत्यां जनसंसदि अस्मै देया मया सीता वीर्यशुल्कां महात्मने। प्रतिज्ञां तर्तुमिच्छामि तदनुज्ञातुमर्हसि सोपाध्यायो महाराज पुरोहित पुरस्कृतः शीघ्रया गच्छ भद्रन्ते द्रष्टुमर्हसि राघवौ। प्रतिज्ञां मम राजेन्द्र निर्वर्तयितुमर्हसि पुत्रयोरुभयोरेव प्रीतिं त्वमुपलप्स्यसे। एवं विदेहाधिपतिर्मधुरं वाक्यमब्रवीत् विश्वामित्राभ्यनुज्ञातः शतानन्दमते स्थितः। दूतवाक्यं तु तच्छ्रुत्वा राजा परमहर्षितः वसिष्ठं वामदेवं च मन्त्रिणश्चैवमब्रवीत्। सुप्तकुशिकपुत्रेण कौसल्यानन्दवर्धनः लक्ष्मणेन सह भ्रात्रा विदेहेषु वसत्यसौ। धृष्टवीर्यस्तु काकुत्स्थो जनकेन महात्मना सम्प्रदानं सुतायास्तु राघवे कर्तुमिच्छति। यदि वो रोचते वृत्तं जनकस्य महात्मनः पुरीं गच्छामहे शीघ्रं मा भूत्कालस्य पर्ययः। मन्त्रिणो भारमित्याहुः सह सर्वैर्मह महर्षिभिः सुप्रीतश्चाब्रवीद् राजा श्वो यात्रेति च मन्त्रिणः। मन्त्रिणस्तु नरेन्द्रस्य रात्रिं परमसत्कृताः ऊषुः प्रमुदिताः सर्वे गुणैः सर्वैः समन्विताः। इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे अष्टषष्टितमः सर्गः।